Namaste devotees. Let's listen to a very powerful and very rare Sri Guru Dattatreya mantra in this video. This mantra is taken from Sri Datta Nakshatra Malika Stotra, and by listening to this mantra with devotion, all difficulties in life will go away quickly, mental peace will be obtained, poverty will be removed, and leadership quality will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Jai Guru Dattatreya. मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रात्मा योगमार्गप्रवर्तकः।